श्री शनि अष्टोत्तर शतनाम स्तोत्रम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिथिकण्ठे निभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः मन्दो मन्द गतिः खज्जो तृप्त संव्रतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुद्धो गुरु काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्येशो राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रह पीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः महाप्रभो महाकालः कालात्मा कालकालकः आदित्य भयदाता च मृत्युरादित्यनन्दनः शतभिदृष्दयिता त्रयोदशी तिथि प्रियः तिथ्यात्मक स्थिति गणो नक्षत्र गणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समी पुष्प प्रियः श्याम स्त्रैलोक्य भयदायकः नीलवासः क्रिया सिन्धुर् नीलाञ्जनचयनच्छविः नीलाञ्जनचयनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिथिकण्ठे निभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः मन्दो मन्द गतिः खज्जो तृप्त संव्रतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुद्धो गुरु काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्येशो राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रह पीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः महाप्रभो महाकालः कालात्मा कालकालकः आदित्य भयदाता च मृत्युरादित्यनन्दनः शतभिदृष्दयिता त्रयोदशी तिथि प्रियः तिथ्यात्मक स्थिति गणो नक्षत्र गणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समी पुष्प प्रियः श्याम स्त्रैलोक्य भयदायकः नीलवासः क्रिया सिन्धुर् नीलाञ्जनचयनच्छविः नीलाञ्जनचयनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिथिकण्ठे निभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक। नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः। मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा। शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृष्दयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः। नीलाञ्जनचयनच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिथिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक। नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः। मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा। शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृष्दयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः। नीलाञ्जनचयनच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिथिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक। नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः। मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृष्दयिता त्रयोदशी तिथिप्रियः तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः नीलाञ्जनचयनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिथिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृष्दयिता त्रयोदशी तिथिप्रियः तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः नीलाञ्जनचयनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिथिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृष्दयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः। नीलाञ्जनचयनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिथिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक। नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः। मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा। शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृष्दयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः। नीलाञ्जनचयनच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिथिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक। नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः। मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा। शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृष्दयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः। नीलाञ्जनचयनच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिथिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक। नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः। मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा। शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृष्दयिता त्रयोदशी तिथिप्रियः। तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः। नीलाञ्जनचयनच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। सौरिः शनश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिथिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानक। नीलांशु क्रोधनो रौद्रो दीर्घसंसृजटाधरः। मन्दो मन्दगतिः खज्जो तृप्तसंव्रतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुद्धो गुरुकाव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैररिस्तथा। शशि मरुत्कुबेरस्य ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेशो ग्रहेश्वरः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च। मित्युरादित्यनन्दनः। शतभिदृष्दयिता त्रयोदशीतिथिप्रियः तिथ्यात्मक स्थितिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। समीपुष्पप्रियः श्याम स्त्रैलोक्यभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयनच्छविः नीलाञ्जनचयनच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। इति श्री शनैश्चर अष्टोत्तरशतनाम स्तोत्रं श्री शनैश्चरार्पणमस्तु। ॐ शं शनैश्चराय नमः।